तु मतलब तो। अस्तु, अधुना वयम् अग्रे पाठं प्रारम्भं कुर्मः। प्रश्नाः सन्ति, अनन्तरं स्वीकरोमि। कृपणा मतलब रिक्वेस्ट के रिक्वेस्ट कृपणः मतलब कंजूस। कृपणः मतलब कंजूस। धन्यवाद। स्वागत। वाक्य व्यवहारः पुस्तकं चलति अधुना। नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः तस्य एतत् अनौपचारिक संस्कृत शिक्षण केंद्रम्। एतस्य संस्कृत भाषा प्रमाणपत्रीय पाठ्यक्रम वर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। संस्कृत भाषा प्रमाणपत्रीय पाठ्यक्रमस्य वाक्य व्यवहारः पुस्तकम्। एतस्य तृतीयः स्तबकः प्रथमः पाठः। तृतीयस्तबकस्य प्रथमं पाठं वयं पठामः। तृतीयस्तबकस्य प्रथमे पाठे वयं क्रियापदानाम् एकं कालं पठितवन्तः। सः कः कालः जानन्ति वा भवन्तः? क्रियापदानां कः कालः अस्ति तृतीयस्तबकस्य प्रथमे पाठे? वर्तमान काल। लंग लकारे भूतकाल। प्रथम पाठ। तृतीयस्तबकः प्रथम पाठ। लंग लकार। लंग लकारः भूतकालः। क्रियापदानां भूतकालं वयं गतवर्गे पठितवन्तः। अहं पठितवान्, वयं पठितवन्तः। वर्तमानकाले अहं पठामि, वयं पठामः। भूतकाले अहम् अपठम्, अहं भूतकालम् अपठम्, वयं भूतकालम् अपठाम। सः अपठत्, तौ अपठताम्, ते अपठन्। त्वं भूतकालम् अपठः, युवां भूतकालम् अपठताम्, यूयं भूतकालम् अपठत। मयूरी महोदयायाः प्रश्नः आसीत् यत् प्रथमपुरुषे अपठत् अत्र तकारस्य अधः अधोरेखा अस्ति, हलन्त इति चिह्नम् अस्ति। अपठत्। अपि च मध्यमपुरुषस्य बहुवचने यूयम् अपठत, अत्र अपि समानं रूपमस्ति। अपठत, अपठत्। केवलम् एकं चिह्नम् अस्ति, चिह्नस्य भेदः अस्ति। तर्हि उच्चारणे भेदः अस्ति, अर्थे भेदः अस्ति, अथवा सर्वं समानम् अस्ति, किम् अस्ति इति प्रश्नः आसीत्। एतस्य अपि समाधानम् अहं करोमि। सः अपठत्, भवान् अपठत्। उच्चारणं ध्यानपूर्वकं शृण्वन्तु। अपठत्, अलिखत्, अवदत्। त
त इति नास्ति। त्वम् अपठः, यूयम् अपठत, सः अपठत्, यूयम् अपठत, सः अलिखत्, यूयम् अलिखत, सः अगच्छत्, यूयम् अगच्छत, अगच्छत् अगच्छत, अपठत् अपठत। तकारस्य उच्चारणे भेदः अस्ति। श्रवणं भवति वा? सुन पा रहे हैं क्या? आम् आचार्य। आम् आचार्य। प्रश्नः अस्ति मयूरी महोदयायाः। उच्चारणे भेदस्य श्रवणं स्पष्टं भवति वा? अपठत् अपठत, अवदत् अवदत, आगच्छत् आगच्छत भवति वा? उच्चारणे भेदस्य श्रवणं स्पष्टम् अस्ति खलु सर्वेषाम्? आम् आचार्य। आम् आचार्य। पहला आधा और दूसरा पूर्ण। सत्यं। प्रथम अस्ति अपठत्। अत्र तकारः अर्धः अस्ति, आधा है। आधे का मतलब है उसके अंदर सपोर्टिंग अकारः अ अथवा कोई स्वर नहीं है। अपठत, त के अंदर अ मिला हुआ नहीं है। अपठत, यूयम् अपठत। अत्र तकारे अकारः अस्ति। त के उच्चारण में सहायता के लिए अ अक्षर स्वर अक्षर है। तो ये दोनों के लिखने में भी फर्क है और उच्चारण में भी फर्क है। अपठत आधा त और अपठत पूरा त। उच्चारण में भी अपठत आधा जब बोलते त वहीं पे रुक जाते हैं और अपठत त त थोड़ा सा लंबा कर त त त त। ये उच्चारणस्य भेदः अस्ति एषः। अस्तु, अर्थे अपि भेदः अस्ति वा? आम्। सः एकवचनं, प्रथमपुरुषस्य एकवचनं। सः अपठत न, उच्चारणं शुद्धं नास्ति, अर्थः सम्यक् नास्ति। सः अपठत्, सः अलिखत न, सः अलिखत्, सः अवदत न, अशुद्धं। सः अलिखत्। सः प्रथमपुरुषः एकवचनम्, अलिखत् प्रथमपुरुषः एकवचन। तो छोटे छोटे चिन्हों का भी अभी आपको ध्यान रखना है, जागरूकता रखनी है। विशेष रूपेण भूतकाले लंग लकारे, ये समस्या आपको विशेष रूप से ध्यान में रखनी है। भूतकाल के लंग लकार के प्रथम पुरुष एकवचन और मध्यम पुरुष बहुवचन, यहाँ पर ये आपको सावधानी विशेष रखनी है। तो सह अपठत मतलब उसने पढ़ा, और यूयम अपठत तुम सबने पढ़ा। यूयम अपठत न, यूयम अपठत। यूयम अलिखत न, यूयम अलिखत। अच्छा, जब सह अपठत कह दिया, भवान अपठत कह दिया, तब कोई दोष ज्यादा नहीं है। बाई चांस यदि उच्चारण वहां व्याकरण की दृष्टि से गलत है, पर फिर भी समझने में सुविधा हो सकती है, आप अनुमान लगा सकते हैं। ठीक है। और यूयम अपठत लिखा या अपठत लिखा तो हम करेक्शन कर सकते हैं। हमारे ध्यान में रहता है कि गलती से मुद्रण दोष है अथवा टंकन दोष है, टाइपिंग अथवा राइटिंग दोष हो सकता है। लेकिन कभी कभी हम सपोर्टिंग सर्वनाम शब्दों का प्रयोग नहीं करते हैं, केवल लिखा है अपठत अथवा अपठत। ऐसी स्थिति में कंफ्यूजन होगा। क्या होगा? संभ्रम हो सकता है कि यहाँ पर प्रथम पुरुष का एक वचन लेना है अथवा मध्यम पुरुष का बहुवचन। तो ये ध्यान रखेंगे। अतः सह अपठत, यु तौ अपठताम, ते अपठन, त्वम अपठः, युवाम अपठतम, यूयम अपठत, अहम अपठम, आवाम अपठाव, वयम अपठाम। समाधानम् अस्ति अधुना सर्वेषाम्? अस्ति तर्हि चैट बॉक्स मध्ये लिखन्तु। आम् आचार्य।
अस्तु, नमो नमः, सर्वेषां स्वागतं। नेहा महोदय स्वागतं, सुषमा महोदय स्वागतं। मयूरी महोदय समाधानमस्ति, भवत्याः प्रश्नः आसीत्। आम् आचार्य, अस्तु, धन्यवाद। स्वागतम्। अस्तु, अन्ये केऽपि प्रश्नाः सन्ति, वयम् अनन्तरं स्वीकुर्मः। अधुना 40 अधिकं 200, 40 अधिकं 200, 240 वाक्यव्यवहारपुस्तकस्य पृष्ठसङ्ख्या, वाक्यव्यवहारपुस्तकस्य पृष्ठसङ्ख्या 40 अधिकं 200। अत्र पर्यन्तं वयं पठितवन्तः। यहाँ तक हमने पढ़ा था और गृह कार्य मैंने दिया था। अहम चिंतयामि, अहम अनुमानं करोमि, सर्वे अपि गृह कार्यं पूर्णं कृतवन्तः। सत्यं खलु? आम् अथवा न? आम् आचार्य। आम् आचार्य जी। अस्तु, क्रियापदानां वर्तमानकालः स्पष्टः अस्ति। बालकः गच्छति। भूतकालः बालकः अगच्छत्। शिक्षकः पाठयति, शिक्षकः अपाठयत्। अहं पाठयामि, अहं पाठयामि, अहम् अपाठयम्। स्पष्टम्? अस्तु, अधुना भवन्तः एतेषां क्रियापदानां गृहे संस्कृतेन सम्भाषणं कुर्वन्ति वा? एतेषां क्रियापदानां प्रयोगं कुर्वन्ति वा? आम् अथवा न? आम् आचार्य। पश्यन्तु, प्रारंभे बहु सरलाः शब्दाः आसन्। चषकः, चमसः, आपने जोश जोश में बहुत प्रयोग किया, लेकिन आगे जैसे जैसे क्रियापदों का प्रयोग आता गया, आप थोड़े शिथिल भी हुए होंगे कि अब किसके साथ बोले ये क्रियापद हम। किंतु यदि आप में से बहुत सारे छात्र बीच बीच में अपडेट देते हैं मुझे कि सर हम प्रयोग करते हैं घर में, अपने परिवारजनों को भी ये चीजें सिखाते हैं, और उनके साथ, क्योंकि हमारे साथ संस्कृत बोलने वाला कोई नहीं है, तो हम घर वाले सदस्यों को ही हम ये सब चीजें सिखाते हैं कि आज क्लास में मैंने ये सीखा। और शुरू में उनकी ओर से उपहास होता था कि क्या बता रहे, क्या सिखा रहे हमें, लेकिन आज वो हमारे साथ बोलते हैं संस्कृत। गच्छति, पठति, लिखति, अशुद्ध भी बोलते हैं, लेकिन बोलते हैं। धीरे धीरे उनका मानसिक जो चिंतन था वो परिवर्तित हुआ है, और आज हमें उनकी ओर से हेल्प मिलती है कि हमें ऐसा नहीं लगता कि हमारे साथ कोई बोलने वाला नहीं है। वो कहते हैं आप हमें बताइए, सुनाइए। तो आप में से बहुत सारे छात्रों ने ये प्रयास किया है, लेकिन अभी भी कई छात्र ऐसे हैं जो ये चीज नहीं कर पाए हैं। संकोच से कह दो, समय की कमी से कह दो, अथवा अपनी ओर से थोड़ी सी इच्छा शक्ति और प्रबलता चाहिए, इसलिए। तो आप लोग भी नहीं किया है शुरू, ये प्रयोग करके देखिए। ज्यादा नहीं, 7-8 दिन, 10 दिन आपको चर्चा करने के लिए जब कोई साथी मिलता है तो वो विषय और आसान हो जाता है। और कभी कभी कुछ चीजें हमें स्वयं तैयार करनी पड़ती है। यदि पूरा रास्ता बना हुआ है, लेकिन रास्ते के अंदर कांटे बहुत है, पक्का रास्ता नहीं है, कच्ची सड़क है, तो आप पूरा रोड बना सकते हैं क्या? आपके पास सामर्थ्य है क्या? नहीं है ना। एक पूरा रास्ता है, नगर पालिका ने काम लिया है अथवा ग्राम पंचायत ने काम लिया है, गांव के बस स्टैंड से लेकर के आपके घर तक, अथवा जो सोसाइटी या नगर में आप रहते हैं तो वहां पर उस पूरे एरिया का रोड आप बना सकते हैं क्या? इतनी शक्ति है कि आपके पास एक व्यक्ति में? नहीं है। पर उस रास्ते में कंकड़ पत्थर है, उससे बचने का उपाय आप एक चप्पल पहन के तो कर सकते हैं ना। जी। आप रोड नहीं बना सकते, लेकिन अपनी सुरक्षा के लिए आप चप्पल तो पहन सकते हैं ना, मजबूत जूते तो पहन सकते हैं। जी अच्छा। को एक साथ संस्कृत नहीं सिखाते, चिंता नहीं, लेकिन हम कम से कम अपने लिए आवश्यक एक माहौल, एक पर्यावरण तैयार करें। और ये आप शुरुआत अपने परिवार से कर सकते हैं। और जिन्होंने शुरुआत की है उनके रेस्पॉन्स मुझे आते हैं, बीच बीच में संदेश आते हैं, सर अभी हम जब भूतकाल पढ़ते हैं, आज्ञात पढ़ते हैं, तो अकेले रिवाइज करने में उतनी सुविधा नहीं होती जितनी हम उनकी सहयोग से कर पाते हैं। यहाँ का क्रियापद पढ़े और घर जाके जब भोजन के लिए बैठते हैं तो भोजनम आनयतु, जलम ददातु, और वो क्रियापद वहां पर हमें ये प्रयोग करने में सुविधा हुई। तो ये प्रयोग आप भी करके देखिए। आप इसको रिवाइज करेंगे तो आपको लगेगा मैं ये कृत्रिम रूप से पढ़ रही, बनावटी रूप से, लेकिन आप उसको प्रयोग कीजिए क्रियापद का। भोजन के समय, टीवी देखते समय, रिमोट कंट्रोल के लिए नियंत्रकम, नियंत्रकम ददातु, सह नियंत्रकम ददाति, अहम नियंत्रकम स्वीकरोमि, सह भोजनम आनयति,
अहम भोजनम आनयामि, अहम भोजनम खादामि, अहम भोजनम अखादम, खाना खाने से पहले अहम भोजनम खादामि, मैं खा रहा हूँ खाते समय, और खाने के बाद अहम भोजनम अखादम, अहम जलम पिबामि, अहम जलम अपिबम। तो ये चीजें धीरे धीरे आप व्यवहार में लाइए, तो आपको कृत्रिम रूप से याद रखने की आवश्यकता नहीं होगी। अस्तु, विषयम अत्र संपन्नं करोमि, अग्रिमम अभ्यासं प्रति गच्छामः। वयं वार्तालापं कुर्मः, संवादं कुर्मः, तदा भाषायाः आवश्यकता भवति। किन्तु भाषायाः शिक्षणस्य अन्यानि अपि सहायक साधनानि सन्ति। न्यूस् पेपर्, वर्तमानपत्रं, वयं वार्तापत्रं पठामः, तत्रापि भाषायाः उपयोगः भवति। पुस्तकानि, ग्रन्थाः, वयं ग्रन्थान् पठामः, तत्रापि भाषायाः प्रयोगः भवति, भाषायाः अभ्यासः भवति। इतोपि सुभाषितं पठामः, अन्यानि वाक्यानि वयं पठामः, तत्र कथापुस्तकम् अथवा कथा, एतदपि भाषाशिक्षणस्य एकं साधनम्। एकां कथां वयं पठामः। अहं पाठ्यपुस्तकं दर्शयामि, एतां कथां पूर्वा महोदया पठतु। प्रयत्नं करोति पठितुं पूर्वा सरदेसाई? नेटवर्क प्रायः सम्यक् नास्ति। ध्वनिः स्पष्टः नास्ति। अस्तु, हाँ, अधुना आगच्छति। अभ्यासः नास्ति नास्ति, ध्वनिः सम्यक्। अस्तु, प्रवीणा महोदया, भवती पठति वा? अनम्यूट करोतु, पठतु। पूर्वा महोदय, तावत् पर्यन्तं नेटवर्क, हाँ, आमां पठतु। पूर्वा महोदय, नेटवर्क सम्यक् करोतु, अन्यथा पुनः जॉइन करोतु। कथायां वर्तमानकालिकक्रियाणां भूतकाले परिवर्तनम्। एतां कथा पठन्तु। इस कथा को पढ़िए। रीड द फॉलोइंग स्टोरी। एकः काकः अस्ति, सः तृषितः भवति, सः जलस्य अन्वेषणं करोति, सर्वत्र पश्यति। प्रवीणा महोदय, एक्सप्रेस मास्तु, लोकल पैसेंजर ट्रेन चालयतु। शनैः शनैः थोड़ा धीरे पढ़िए, आराम से। पुनः प्रारंभं करो। एकः काकः अस्ति, सः तृषितः भवति, सः जलस्य अन्वेषणं करोति, सर्वत्र पश्यति, कुत्रापि जलम् एव न अस्ति। सः सर्वत्र भ्रमति, सुदूरं गच्छति, एकं घटं पश्यति, जलं पातुं न शक्नोति, सः एकम् उपायं चिन्तयति, शिलाखण्डान् आनयति, घटे स्थापयति, पुनः बहु शिलाखण्डान् आनयति, घटे स्थापयति, जलम् उपरि आगच्छति, काकस्य आनन्दः भवति, काकः सन्तोषेण जलं पिबति, स्वनिगं गच्छति, सुखेन जीवनं यापयति। सुंदरम, बहु उत्तमं। यापयति एकं नूतनं क्रियापदमस्ति। यापयति, जीवन यापनं करोति। हिंदी भाषायां, मराठी भाषायां
गुजराती भाषायामपि एषः शब्दः अस्ति जीवनयापन। अन्य भाषासु अपि भवति। यापनं यापयति, जीवनं यापयति, जीवनयापनं करोति। कः अर्थः एतस्य? बिताना, सुखे से बिताना। हाँ, जीवन व्यतीत करना, जीवन बिताना। हाँ, इतोपि नूतनं किमपि क्रियापदम् अस्ति वा अत्र? अस्तु, एकवारम् अनन्या महोदय पुनः एतां कथां पठतु। आम् आचार्य। कथायां वर्तमानकालिका क्रियाणां भूतकाले परिवर्तनम्। एतां कथां पठन्तु। एकः काकः अस्ति। सः तृषितः भवति। सः जलस्य अन्वेषणं करोति। सर्वत्र पश्यति, कुत्रापि जलम् एवं न अस्ति। सः सर्वत्र भ्रमति, सुदूरं गच्छति, एकं घटं पश्यति, जलं पातुं न शक्नोति। सः एकम् उपायं चिन्तयति, शिलाखण्डान् आनयति, घटे स्थापयति, पुनः बहु शिलाखण्डान् आनयति, घटे स्थापयति, जलम् उपरि आगच्छति। काकस्य आनन्दः भवति। काकः सन्तोषेण जलं पिबति, स्वनीडं गच्छति, सुखेन जीवनं यापयति। अहं पठामि आचार्य। पर्याप्तम्, अन्यम् अवसरं ददामि अहम् आवश्यकतानुसारं। कथायाः पठनम् इति एकं माध्यमं भाषाशिक्षणस्य, इतोपि बहूनि साधनानि सन्ति। अस्तु, कथां पठितवन्तः वयं। कोकिला महोदय, अत्र कथायां क्रियापदानि सन्ति वा? क्रियापद अस्ति वा? क्या क्या क्रियापद है वो बोलने का है? हाँ, सत्यम्। अस्ति, भवति, करोति, पश्यति, अस्ति, भ्रमति, गच्छति, पश्यति, शक्नोति, चिन्तयति, आनयति, सुन्दरं, स्थापयति, समीचीनम्। आगच्छति, भवति, पिबति, यापयति। अस्तु, समीचीनं, बहु उत्तमं। पश्यतु, अत्र क्रियापदम् अस्ति, क्रियापदानि सन्ति, वयं जानीमः। अस्तु, अस्ति क्रियापदम् अस्ति, किन्तु कः कालः क्रियापदस्य? वर्तमानकालः। कः लकारः? लकारस्य नाम वदन्ति वा? लट् लकार वर्तमानकाल। लट् लकार वर्तमानकालः। समीचीनं, बहु सुन्दरम्। अस्तु, इतोपि क्रियापदमस्ति, सः तृषितः भवति। तृषितः भवति इति अर्थं जानन्ति वा? प्यास लगा हुआ। मम अहं तृषितः भवामि, मम जलम् आवश्यकम्, अहं जलम् अन्वेषयामि। अस्ति वा जलं? स्वल्पम् अस्ति। तो अहं तृषितः अस्मि, अहं जलं पिबामि। सन्तोषः भवति। काकः तृषितः भवति। काकस्य जलम् आवश्यकं, सः अन्वेषणं करोति। वर्तमानकालः, अद्य कथा अस्ति, वर्तमानकालः। पुरातनकालस्य कथा अस्ति, प्राचीनकालस्य कथा अस्ति, भूतकालः। तर्हि अत्र क्रियापदम् अस्ति, भवति, पिबति, वर्तमानकालस्य क्रियापदानि। एतस्य क्रियापदस्य वयं परिवर्तनं कर्तुं शक्नुमः वा? भूतकाले परिवर्तनम्? तर्हि कः प्रयत्नं करोति? एकः काकः अस्ति। एतत् वाक्यं, केवलम् एतत् वाक्यं परिवर्तनं करोतु। कः परिवर्तनं करोति? अहम् आचार्य। महोदया करोतु।
एकः काकः आसीत् सः तृषितः अभवत् सः जलस्य अन्वेषणम् अकरोत् सर्वत्र सुंदर, पर्याप्तम् अपश्यत्। पर्याप्तं, बहु सुंदरं। मीना रावल, मीना महोदय, स्वागतम्। आमाचार्य, कुत्रापि जलम् एवं न आसीत्। जलम् एव, एवं शब्दः अपि अस्ति, एव शब्दः अपि। अत्र एव शब्दः। कुत्रापि जलम् एव न आसीत् सर्वत्र अभ्रमत् सुदूरम् अगच्छत् एकं घटम् अपश्यत् जलं पातुं न अशक्नोत् सः एकम् उपायम् अचिन्तयत्। सुन्दरं, बहु उत्तमं, पर्याप्तम्। अन्यः कः प्रयत्नं करोति? अहं वदामि। चन्द्रिका महोदया उक्तवती। अन्यः कोऽपि नूतनः? आशावरी महोदय आगच्छति, स्वागतम्। विपिन महोदय, भवान् प्रयत्नं करोति? पूर्वा महोदय, स्वागतम्। पूर्वा महोदय करोतु। पूर्वा महोदय, आवाज आ रही है? शिलाखंडान अनयति अनयति अनयत् अनयत घटे अस्थापयत् पुनर्बहु शिलाखंडान अनयत घटे अस्थापयत् जलम उपरि आगच्छत् काकस्य आनंद अभवत् काकः संतोषेण जलम् अपिबत् स्वनिडः अगच्छत् सुखेन जीवन अयापयत्। सुन्दरं, बहु उत्तमम्, उत्तमः प्रयत्नः, अभिनन्दनम्। धन्यवादः। पश्यतु, अत्र अस्ति शिलाखण्डान् नयति क्रियापदम् अस्ति अथवा आनयति अस्ति? आनयति आनयति आनयति। पुनः बहुशिलाखण्डान् नयति अस्ति अथवा आनयति अस्ति? नयति क्रिया, समीचीनं। नयति क्रियापदम् अस्ति, तर्हि भूतकालः अनयत्। गच्छति अगच्छत्, पठति अपठत्, किन्तु क्रियापदम् अस्ति आनयति, तर्हि भूतकालः भवति आनयत्। आनयति आनयत् न आनयत्। आगच्छति आगच्छत् न आगच्छत्। आह्वयति आह्वयत्। आरोहति, तर्हि आरोहत् न आरोहत्। सः शिलाखण्डम् आनयत्, सः पुनः बहुशिलाखण्डान् आनयत्। समीचीनम्, उत्तमः प्रयत्नः। विपिन महोदय, एतां कथां पुनः पठतु, पूर्णां कथां भूतकाले। एकः काकः आसीत् सः तृषितः अभवत्। विपिन महोदय, पीछे से आवाज बहुत, ध्वनिः इको भवति, पुनः श्रवणं भवति। माइक किंचित सम्यक् करोतु। और आसीत् और आसीत् उच्चारणे भेदः अस्ति। आसीत् आसीत्। एकः काकः आसीत् सुन्दर। तृषितः अभवत् सः जलस्य अन्वेषणम् अकरोत् सर्वत्र अपश्यत् कुत्रापि जलम् एव न आसीत् सः सर्वत्र अभ्रमत् सुदूरम् अगच्छत् एकं घटम् अपश्यत् जलं पातुं न अशक्नोत् सः एकम् उपायम् अचिन्तयत् शिलाखण्डान्
आनयत् घटे अस्थापयत् पुनः बहुशिलाखण्डान् आनयत् घटे अस्थापयत् जलम् उपरि आगच्छत् काकस्य आनन्दम् अभवत् काकः सन्तोषेण जलम् अपिबत् स्वनिडम् अगच्छत् सुखेन जीवनम् अयापयत्। सुन्दरम्, उत्तमः प्रयत्नः अस्ति। पश्यतु, सर्वेपि एवम् अभ्यासं कर्तुं शक्नुवन्ति। क्रियापदानां भूतकाले परिवर्तनम्। अत्र अहं सर्वेषां कृते अवसरं दातुं न शक्नोमि, किन्तु एतां कथां गृहं गच्छन्तु, स्वपरिवारे श्रावयन्तु। कथां श्रावयितुं शक्नुवन्ति। लघु लघु बालकः अस्ति, बहुत सारे छात्र यहाँ से संस्कृत सीखते हैं और सीखने के बाद वो मैं एक दो कथा मैंने YouTube पर भी डाली है, आप देख सकते हैं वहां पर। तो कथा क्या करते हैं, यहाँ सुनते हैं, परिवार में बच्चों को ये संस्कृत सिखाते हैं। आप यहाँ सीख रहे, बेटा है, पोता है, उनको सिखाते हैं और सिखाते समय काकः, कच्छपः, शशः ये दिखाते और बाद में कथा सुनाते हैं। तो एक कथा उनको भी सिखाई जा सकती है और कथा सिखाने से आपका अभ्यास होगा और उनको कुछ नया मिलेगा। बच्चों के लिए भाषा कभी बंधन नहीं बनती है। जो आप सिखाते उस भाषा में वो बोल सकते हैं, सुन सकते हैं, समझ सकते हैं। यदि घर के लोग उनके साथ हिंदी बोलते हैं और आप संस्कृत बोलते हैं तो बच्चा आपके साथ आके संस्कृत ही बोलेगा, उनके साथ हिंदी बोलेगा, उसको ऑटोमेटिक ये सब पता चलता है। तो इस तरह से भी आप इस कथा का अभ्यास कर सकते हैं। और ये कथा बहुत पुरानी है, आपने बचपन में सुनी हुई है। तो कथायाः बोधः कठिनः नास्ति, केवलं भाषा माध्यम परिवर्तनम् अस्ति। अस्तु, मारिया महोदय प्रयत्नं करोतु। अर्धां कथां भवती पठतु, अर्धां कथां आचार्य अहं वदामि वा? आमां वदतु, प्रारम्भं करोतु। अर्धां कथां वदतु, अग्रे अहं सूचयामि, सः वदतु। आम् आचार्य। श्रीमान शिरीष महोदय, अर्धां कथां भवान् पठिष्यति वा? आम् महोदय। अस्तु, तर्हि अहं वदामि, तत्र पर्यन्तं मारिया महोदय पठतु, अग्रे श्रीमान शिरीष महोदय। आम् आचार्य। पठतु, प्रारम्भं। काकः आसीत्, सः आसीत्, उच्चारणे ध्यानम्। आसीत् अर्थभेदः अस्ति, आसीत् भिन्नम्। सः तृषितः अभवत्, सः जलस्य अन्वेषणम् अकरोत्, सर्वत्र अपश्यत्, कुत्रापि जलम् एव न आसीत्, सः सर्वत्र अभ्रमत्, सुदूरम् अगच्छत्, एकं घटम् अपश्यत्, जलं पातुं न अशक्नोत्। सुन्दरं, बहु उत्तमं, पर्याप्तं, सम्यक् अस्ति। हाँ, भूतकाले उच्चारण समय आसीत्, आसीत्, अपठत्, अपठत, अत्र विशेषम् अवधानम् आवश्यकम्। अन्यत् सर्वं कदाचित् लघु दोषः अस्ति, चलति, किन्तु अत्र विशिष्टम् अवधानम् आवश्यकम्। अस्तु, अग्रे श्रीमान शिरीष महोदय। सः एकम् उपायम् अचिन्तयत्, शिलाखण्डान् आनयत्, स्थापयत्, पुनः बहुशिलाखण्डान् आनयत्, घटे अस्थापयत्, जलम् उपरि आगच्छत्, काकस्य आनन्द अभवत्, काकः सन्तोषेण जलम् अपिबत्, स्वनिडम् अगच्छत्, सुखेन जीवनम् अयापयत्। सुन्दरं, बहु उत्तमं। पश्यन्तु, प्रायः एषा कथा सर्वेषां स्पष्टा अस्ति। एतस्य अनुवादस्य आवश्यकता अस्ति वा? नास्ति। वर्तमानकाले अस्ति तर्हि अर्थः वर्तमानकालस्य। लङ्लकारे अस्ति क्रियापदम् अथवा लङ्लकारे क्रियापदानि सन्ति तर्हि
भूतकालस्य अर्थः भवति। एकः काकः अस्ति, कः अर्थः? एक कौवा था। एक कौवा है। अस्ति कौवा अस्ति है। अस्ति मतलब छह। हाँ। एक कौवा है। और एकः काकः आसीत् इत्युक्ते किम्? एक कौवा था। था। सः घटं पश्यति, कः अर्थः? उसने मटके को देखा। ध्यान से बोलिए, मैं पूछ के आ रहा हूँ, मेरे पास बोलिए। मटके को देखता है। एक मिनट थोड़ा धीरज रखिए, बंद कीजिए माइक। सर्वे माइक म्यूट कुर्वन्तु। मम प्रश्नं शृण्वन्तु। वर्तमानलोके अथवा भूतलोके मा भ्रमन्तु। सः घटं पश्यति, कः अर्थः? तेणे घड़ाने जोयो। घटम घड़ाने। तेणे घड़ो जोयो। मटके को देख रहा है। मंजुला महोदया, मम प्रश्नं शृणोतु। जागृति महोदया, मारिया महोदया। सः घटं पश्यति। अहं प्रश्नं पृच्छामि, प्रश्नं ध्यानपूर्वकं शृण्वन्तु। सः घटं पश्यति क्रियापदमस्ति। उसने घड़ा को देखा। वह घड़े को देखता है। पश्यति क्रियापदं कस्य कालस्य अस्ति? वर्तमान काले। अर्थम किम वदति? देखा कैसे बनेगा अर्थ? घड़ा ने जुए को देख रहा है। देखता है। हाँ, वह घड़े को देख रहा है अथवा देखता है। हाँ, उसने घड़े को देखा, ये अर्थ पश्यति का नहीं है। सह घटम पश्यति। उत्तर हमें आता है पर कभी देख रहा है। हाँ, हमें उत्तर आता है पर कभी कभी हम क्या करते हैं, उत्साह में, जोश में, वो वर्तमान काल है, भूतकाल है, वो नहीं देख पाते। जानते हुए भी ये गलती जो होती कब होती है? उत्साह में। कभी कभी उत्साह में भी गलती होती है। सह घटम पश्यति। पश्यति अर्थात वह घड़े को देखता है। अधुना द्वितीयं वाक्यं शृण्वन्तु। सः घटम अपश्यत्। अधुना अर्थं वदन्तु। उसने घड़े को देखा। हाँ, अधुना सः अर्थः अस्ति यम् अर्थं पूर्वम् उक्तवन्तः। सः घटं पश्यति। उसने घड़े को देखा। सः तृषितः भवति, कः अर्थः? वह प्यासा है। उसको लगी है। उसे प्यास लगी है। हाँ, वह प्यासा होता है अथवा उसे प्यास लगती है। समीचीनम्। सः तृषितः भवति। वह प्यासा होता है अथवा उसे प्यास लगती है। सः जलस्य अन्वेषणं करोति। अन्वेषणं सः ढूंढना। जलम अन्वेषयति। जलस्य अन्वेषणं करोति। वह जल खोजता है। वो जल को ढूंढता है। जल की खोज करता है। ते पानी ने शोधे छे। समीचीनं। सः जलस्य अन्वेषणम् अकरोत्। कः अर्थः? उसने पानी ने शोधी। उसने जल को ढूंढा। खोज रहा था। उसने जल को ढूंढा। अस्तु, अर्थः स्पष्टः अस्ति। वर्तमान काले, भूतकाले। अस्तु, एकाम् इतोपि कथां वयं पश्यामः। अत्र तु अधोरेखां कृतवन्तः। अग्रे एका इतोपि कथा अस्ति। अत्र एतां कथां पठन्तु। उपरि कथायाम् अधोरेखया निर्दिष्टानां पदानां क्रियापदानां भूतकालरूपाणि अधस्तनकथायाम्, अधः कथा अस्ति तत्र लिखन्तु। उपरि लिखितवन्तः अत्र लिखन्तु। अत्र कथां पूर्तिं कुर्वन्तु। अस्तु, अग्रे चलामः। एका कथा इतोपि अस्ति।
अभ्यासः 31 अधिकं 100। अहं पठामि आचार्य। अहं पठामि। सः अभ्यासः 31 अधिकं 100। अत्रापि एका कथा अस्ति, एतां कथां पठतु कोकिला महोदय। पृष्ठसङ्ख्या 240 अधिकं 200। अभ्यासः 31 अधिकं 100। पाठ्यबिन्दु कथायां वर्तमानकालिकक्रियाणां भूतकाले परिवर्तनम्। एतां कथां पठन्तु। कश्चन बालकः अस्ति। सः अलसः अस्ति। सः प्रतिदिनं समयेन विद्यालयं न गच्छति। एकदा सः उद्यानं गच्छति। तत्र एकं काकं पश्यति। सः काकं क्रीडार्थम् आह्वयति। काकः वदति, मम समयः नास्ति इति। अनन्तरं सः एकं शुकं पश्यति। बालकः शुकं क्रीडार्थम् आह्वयति। शुकः अपि मम समयः नास्ति इति वदति। अनन्तरम् एकां पिपलिकां पश्यति। क्रीडार्थम् आह्वयति च। पर्याप्तम्। अग्रे चन्द्रिका महोदय कथां पूर्णां कर्तु। सः शुकम् आह्वयति इतः पठतु। सः शुकं क्रीडार्थम् आह्वयति। शुकः अपि मम समयः नास्ति इति वदति। अनन्तरम् एकां पिपीलिकां पश्यति। क्रीडार्थम् आह्वयति च। तदा पिपलिका अपि समयः नास्ति इति वदति। बालकः सर्वं शृणोति। तस्य लज्जा भवति। सर्वे स्वस्वकार्ये निरताः इति जानाति। विद्यालयं समयेन गच्छति। सम्यक् पठति च। सुन्दरं, बहु उत्तमं। कथा अस्ति, कथायां क्रियापदानि सन्ति, शब्दाः सन्ति। सर्वेषां परिचयः भवति वा? अपरिचितः शब्दः अस्ति वा अत्र कोऽपि? निरताः, व्यस्ताः। कश्चन इत्युक्ते एकः, कोऽपि, कोई एक। कोई एक। अस्तु। श्रीमान संजय महोदय एतां कथां भूतकाले परिवर्तयति वा? आम् आचार्य, प्रयत्न करोतु। आम्, करोतु प्रयत्नम्। अन्ये सर्वेपि प्रयत्नं कुर्वन्तु स्वस्थाने। अत्र मौखिकं प्रयत्नं संजय महोदय। आम् आचार्य। कश्चन बालकः आसीत्। उच्चारणं पश्यतु। कश्चन नकारस्य अधः रेखा अस्ति वा हलन्त चिह्नं? तर्हि कश्चन नास्ति, तर्हि कश्चन। कश्चन बालकः आसीत्। सः आलसः आसीत्। सः प्रतिदिनं समयेन विद्यालयं न अगच्छत्। एकदा सः उद्यानम् अगच्छत्। तत्र एकं काकम् अपश्यत्। सः काकं क्रीडार्थम् आह्वयत्। काकः अवदत्, मम समयः नास्ति इति। अनन्तरं सः एकं शुकम् अपश्यत्। बालकः शुकं क्रीडार्थम् आह्वयत्। शुकः अपि मम समयः नास्ति इति अवदत्। अनन्तरम् एकां पिपलिकाम् अपश्यत्। क्रीडार्थम् आह्वयत् च। तदा पिपलिका
अपि समयः नास्ति इति अवदत्। बालकः सर्वत्र सर्वम् अशृणोत्। तस्य लज्जा अभवत्। सर्वे स्वकार्यं निरताः इति अजानत्। विद्यालयं समयेन अगच्छत्। सम्यक् अपठत् च। सुन्दरं, बहु उत्तमम्। उत्तमः प्रयत्नः। कश्चन, एतादृश बहवः शब्दाः सन्ति। अस्माकम् अभ्यासः अस्ति स्वस्य अभ्यासे कुत्रचित् परिवर्तनम् अस्ति। कश्चन, कश्चन, सः आलसः अस्ति अथवा अलसः अस्ति? अलसः। अलस इत्युक्ते आलसी, आलस्ययुक्तः। किन्तु संस्कृतभाषायाम् आलसः इति शब्दः भिन्नः। आलसः इत्युक्ते आलस्यम्। अत्र शब्दः अस्ति अलसः, शुद्धः शब्दः अलसः। उच्चारणसमये एतस्य अपि किञ्चित् किञ्चित् अवधानं कुर्मः वयं। किन्तु प्रयत्नः उत्तमः अस्ति, समीचीनम्। आम् आचार्य, धन्यवादः। अभिनन्दनं। सर्वे अपि उत्तमं प्रयत्नं कृतवन्तः, सर्वेषाम् अभिनन्दनम्। एतां कथाम् अधः लिखन्तु। लेखितुं शक्नुवन्ति? सर्वेषां कृते अवसरः अस्ति। कथा सरला अस्ति खलु? समीचीनम्। अस्तु, अधुना वयम् एकं पाठं पठामः। वाक्यविस्तरः पुस्तकस्य पाठः अस्ति। अधुना वयं पुस्तकं परिवर्तयामः। एतम् एव पाठं वयम् एतमेव क्रियापदं वयं वाक्यविस्तरः पुस्तके पठामः। वाक्यविस्तरः पुस्तकम् उद्घाटयामः। पंचदशः पाठः। 14 पाठपर्यन्तं वयं तत्र पठितवन्तः। उपदेशः इति पाठं पठितवन्तः खलु सर्वे? समीचीनं। तर्हि अद्य वयं 15 पाठं 15 पाठ पठामः। पाठस्य नाम अस्ति, किं नाम अस्ति? वीरांगना लक्ष्मीबाई। अहं वदामि। वीरांगना लक्ष्मीबाई। अहं ददामि अवसरं सर्वेभ्यः। सर्वेषाम् अवसरः आवश्यकः, सर्वेषां परीक्षणमपि आवश्यकम्। वीरांगना लक्ष्मीबाई। नेहा महोदया, भवती पठति वा एतं पाठं? नेहा जोशी। जी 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 आचार्य जी। स्वागतम्। पुस्तकं हस्ते अस्ति? जी अस्ति। स्वीकरोतु, पठतु। मैं अपनी अलमारी में रखूंगी। पृष्ठतः ध्वनिः अस्ति, किञ्चित् शान्तः भवतु। जी जी। पञ्चदशः पाठः। वीरांगना लक्ष्मीबाई। लङ् लकारः भूतकालः। अस्माकं राष्ट्रः भारतवर्षम्। 1947 1947 तमे ईश्वरी वर्षे भारतदेशे स्वतन्त्रः अभवत्। आङ्ग्लदेशीयाः अत्र शासनम् अकुर्वन्। स्वाधीनतायै अनेकानि आन्दोलनानि अभवन्। स्वतन्त्रतायै देशभक्ताः धनम् अयच्छन्। युवकाः स्वप्राणान् अत्यजन्।
लक्ष्मीबाई एकाः प्रमुखः सेनानायिका आसीत्। तस्याः जनकः जननी च बिठूरराज्ये अवसताम्। लक्ष्मीबाई शस्त्रज्ञाने अश्वारोहणे च निपुणा आसीत्। तस्याः विवाह गंगाधरेण सह अभवत्। सुंदरम, बहु उत्तमं, बहु उत्तमं, पर्याप्तम्। हाँ, अग्रे भारती जाधव, भारती महोदय पठति भवती? आशावरी महोदय भवती पठति वा? आम् आचार्य। स्वागतम्, अनुवर्तयतु अग्रे। तस्याः विवाहः गंगाधररावस्य असमये एव मृत्युः अभवत्। आङ्ग्लसेनानायकः युरोजः अकथयत् राज्ञी आत्मसमर्पणं करोतु इति। वीराङ्गना लक्ष्मीबाई अवदत्, भारतीया नारी प्राणान् त्यजति किन्तु शत्रोः अग्रे समर्पणं न करोति। झांसी राज्यं मम अस्ति, अहं झांसी राज्यं न दास्यामि इति। सा आङ्ग्लैः सह भीषणं युद्धम् अकरोत्। अन्ते सा प्राणान् अत्यजत्। अद्यापि झांसीदुर्गे विजितान् स्वरान् जनाः स्मरन्ति। सुंदरम, अग्रे। उत्तराणि लिखन्तु। समीचीनं, पर्याप्तम्। हाँ, अग्रे कः पठितुम् इच्छति? अहं पठामि। भारती महोदय स्वागतम्। ध्वनिं सम्यक् करोतु, ध्वनि बाधा अस्ति। अस्माकं 1990 ध्वनिः सम्यक् नास्ति भारती महोदय, व्यवधानमस्ति। नेटवर्क सम्यक् अस्ति अथ पश्यतु। एकवारं म्यूट् करोमि, अहं म्यूट् करोमि। मंजुला महोदय। जी आचार्य जी, स्वागतम्। पंचदश पाठः वीरांगना लक्ष्मीबाई। लट्लकारः भूतकालः। लट्लकारः लङ्लकार लङ्लकार क्षम्यताम्। अस्माकं राष्ट्रं भारतवर्षम्। 1947 तमे ईस्वीये वर्षे भारतदेशः स्वतन्त्रः अभवत्। आङ्ग्लदेशीयाः अत्र शासनम् अकुर्वन्। स्वाधीनतायै अनेकानि आन्दोलनानि अभवन्। स्वतन्त्रतायै देशभक्ताः धनम् अयच्छन्। युवकाः स्वप्राणान् अत्यजन्। लक्ष्मीबाई एका प्रमुखा सेनानायिका आसीत्। तस्याः जनकः जननी च बिठूरराज्ये अवसताम्। लक्ष्मीबाई शस्त्रज्ञाने अश्वारोहणे च निपुणा आसीत्। पर्याप्तं, बहु सुन्दरम्। धन्यवादः। स्वागतम्। रानी पाठक, रानी महोदय पठति? आम् आचार्य। स्वागतम्। तस्याः विवाहः गंगाधरेण सह अभवत्। गंगाधररावस्य असमये मृत्युः अभवत्। आङ्ग्लसेनानायकः युरोजः अकथयत् राज्ञी आत्मसमर्पणं करोतु। वीराङ्गना लक्ष्मीबाई अवदत्, भारतीया नारी प्राणान् त्यजति किन्तु शत्रोः अग्रे समर्पणं। झांसी राज्यम् अस्ति, अहं झांसी राज्यं न दास्यामि इति। पर्याप्तं, बहु सुन्दरम्। एतम् एव परिच्छेदं पुनः पठतु। पर्याप्तं रानी महोदय, किंचित ध्वनि क्लेशः अस्ति पृष्ठतः। पीछे से आवाज कुछ गड़बड़ हो रही।
अस्तु, सुषमा महोदय, सुषमा तोपकर, हाँ स्वागतम्। भवती पठति वा? किन्तु शत्रुः न, तस्याः विवाहः, इतः पुनः पठतु। एक मिनिट। तस्याः विवाहः गंगाधरेण सह अभवत्। गंगाधररावस्य असमये एव मृत्युः अभवत्। आङ्ग्लसेनानायकः यूरोजः अकथयत् राज्ञी आत्मसमर्पणं करोतु इति। वीरांगना लक्ष्मीबाई अवदत्, भारतीया नारी प्राणान् त्यजति, किन्तु शत्रोः अग्रे समर्पणं न करोति। झांसी राज्यं मम अस्ति, अहं झांसी राज्यं न दास्यामि इति। सा आङ्ग्ले सह भीषणं युद्धम् अकरोत्। अन्ते सा प्राणान् अत्यजत्। अद्यापि झांसी दुर्गे गुञ्जितान् स्वरान् जनाः स्मरन्ति। सुन्दरं, बहु उत्तमम्। एतां कथां वयं पठितवन्तः, एतं पाठं पठितवन्तः। अस्माकं देशः अस्ति, अस्माकं देशस्य नाम किम् अस्ति? भारतवर्षम्। अस्माकं देशस्य नाम भारतवर्षम्। अस्माकं राष्ट्रस्य नाम भारतवर्षम्। राष्ट्रशब्दः नपुंसकलिङ्गे अस्ति, देशशब्दः पुल्लिङ्गे। अस्माकं देशः भारतवर्षम्, अस्माकं राष्ट्रं भारतवर्षम्। भारतदेशः अस्ति, भारतदेशः वर्तमानसमये भारतदेशः स्वतन्त्रः अस्ति। वर्तमानसमये भारतदेशः स्वतन्त्रः अस्ति। स्वतन्त्रः इत्युक्ते अहम् इच्छामि तत्र गन्तुं शक्नोमि, अहम् इच्छामि तत् कार्यं कर्तुं शक्नोमि। किन्तु वर्षं 47 अधिकं 90 वर्षं, तस्मात् वर्षात् पूर्वं, ततः पूर्वम् अस्माकं देशः स्वतन्त्रः न आसीत्। अस्माकं देशः परतन्त्रः आसीत्। अधुना भारतदेशे लोकतन्त्रम् अस्ति। अस्माकं राजा, अस्माकं प्रधानमन्त्री भवति। अत्र निर्वाचन प्रक्रिया लोकद्वारा, जनद्वारा सम्पादिता भवति। जनाः लोकतन्त्रे शासकस्य चयनं कुर्वन्ति इच्छानुसारं। किन्तु पुरातनकाले, प्राचीनकाले अत्र आङ्ग्लजनः शासनम् अकरोत्। आङ्ग्लजनौ शासनम् अकुरुताम्। आङ्ग्लजनाः शासनम् अकुर्वन्। तदा स्वेच्छा व्यवहारः न आसीत्, स्वतन्त्रता न आसीत्, परतन्त्रता आसीत्। आङ्ग्लः वदति तथा करोतु, सः न वदति तत् कर्तुं न शक्नोति। एवं वयं कार्यं कुर्मः, व्यवसायं कुर्मः, तस्य अत्यधिकं करदानं टैक्स तेषां कृते दद्मः। सः न इच्छति तत् कार्यं कर्तुं न शक्नुमः। टैक्स दत्वापि सर्वाणि कार्याणि कर्तुं न शक्नुमः। किन्तु भारतदेशः परतन्त्रः अभवत्। जनाः कष्टम् अनुभवन्ति। तस्य कष्टस्य निवारणार्थं देशे अनेके जनाः, अनेके युवकाः, न केवलं पुरुषाः अपि तु महिलाः अपि देशस्य स्वतन्त्रतार्थं बहुविधानि कार्याणि कृतवन्तः। केचन क्रान्तिकारिरूपेण कार्यं कृतवन्तः, केचन क्रान्तिकारिणां सहायतां कृतवन्तः, केचन
स्वयं युद्धं कृतवन्तः केचन ये युद्धं कुर्वन्ति तेषां सहायतां कृतवन्तः। किम् अपि करोमि अस्माकं देशः स्वतन्त्रः भवतु इति भावेन ते बलिदानम् अपि कृतवन्तः, प्राणत्यागम् अपि कृतवन्तः। केचन विदेशी वस्तूनां विरोधं कृतवन्तः। स्मरन्ति वा भवन्तः? विदेशी कृतवन्तः। लोकमान्य तिलक, हाँ, लोकमान्य तिलक महोदयः, वीर सावरकरः, अन्ये अपि बहुजनः। महात्मा गांधी महोदयस्य अपि नाम आगच्छति, असहयोग आंदोलनं कृतवान्। नेताजी सुभाष चंद्र बोस, नेताजी सुभाष चंद्र बोसः, भगत सिंहः, एते सर्वे क्रान्तिमार्गद्वारेण, क्रान्तिवीराः क्रान्तिमार्गद्वारेण एतेषाम् आङ्ग्लजनानां प्रखरं प्रबलं विरोधं कृतवन्तः। स्वतन्त्रता केवलम् एवमेव स्वतन्त्रतां ददातु इति याचना द्वारा प्राप्ता नास्ति, बलिदानपूर्वकं स्वतन्त्रतां वयं प्राप्तवन्तः। किन्तु तस्याः स्वतन्त्रतायाः ये नायकाः सन्ति, कोऽपि एकः नायकः नास्ति। अनेके वीराः अत्र स्वस्य जीवनस्य प्राणाहुतिं दत्तवन्तः, बलिदानं दत्तवन्तः। तेषु अनेके वीराः सन्ति येषां नाम अद्य अपि वयं न जानीमः। ये वीरा भारतस्य स्वतन्त्रतार्थं, किन्तु तान् सर्वान् अपि वयं श्रद्धापूर्वकं प्रणमामः। तेषां बलिदानकारणेन अद्य वयं स्वतन्त्राः स्मः। ते जीवनं दत्तवन्तः, प्राणत्यागं कृतवन्तः, किन्तु वयम् अद्य स्वतन्त्राः स्मः। अस्माकं कर्तव्यमस्ति वयं तान् अस्माकं वीरान् वीराङ्गनाः च श्रद्धापूर्वकं स्मरामः। तेषां जीवनस्य उत्कृष्टान् गुणान् वयं स्वजीवने धारयामः। राष्ट्रस्य कृते यदि कष्टम् आगच्छति तदपि हसित्वा आनन्देन सहामः इति शिक्षां वयं स्वीकुर्मः। एतेषु वीरेषु एतासु वीराङ्गनासु च एका अन्यतमा वीराङ्गना अस्ति, महाराज्ञी लक्ष्मीबाई। रानी लक्ष्मीबाई अथवा महारानी लक्ष्मीबाई अथवा झांसी वाली रानी इति नाम्ना सा इतिहासे प्रसिद्धा अस्ति। कवयित्री सुभद्रा कुमारी चौहान एकं काव्यं लिखितवती, श्रुतवन्तः वा भवन्तः? आम् आचार्य। किं काव्यं तत्? न श्रुतवन्तः? काव्यं श्रुतवन्तः किन्तु का लिखितवती इति न जानीमः। खूब लड़ी मर्दानी वो तो झांसी वाली रानी। कवितां जानीमः किन्तु कवयित्रीं न जानीमः। सत्यं खलु? उत्तमः छात्रः। अस्तु, शाहरुख खानं जानन्ति वा? तस्य जनकस्य नाम किम्? शाहरुख खानस्य जनकस्य नाम न जानन्ति। तस्य पत्न्याः नाम किम्? गौरी खान। गौरी खान। पुत्रस्य नाम किम्? अब्राम। आर्यन खान। आर्यन खान। अस्तु, सलमान खानस्य परिवारं जानन्ति? अक्षय कुमारस्य परिवारं परिवारं नास्ति। गुरुजी सब्जेक्ट बदल गया। बॉलीवुड आ गया ना? अस्तु, अक्षय कुमारं जानन्ति वा? सबकी आवाज भी बढ़ गई, देखा ना गुरुजी? हाँ महोदय, कुमार जानामि। हाँ, अक्षय जानन्ति? आचार्य सुभद्रा कुमारी चौहान का नाम सुभद्रा और बड़ी के बारे में बताइए। बता तो वही लेकर आ रहा हूँ मैं, वही लेकर के आ रहा हूँ, इसीलिए जरूरी है ये। अक्षय कुमारम जानन्ति? अक्षय बहुत हेल्प किया है, परिवार नहीं जानते हैं। अक्षयस्य पत्नीं जानन्ति, पुत्रं जानन्ति। वयं सेना के जवानों को बहुत मदद की है, इसलिए जानते हैं। जी जी।
शाहरुख खान को नहीं जानते हैं। समीचीनम् अस्तु वयम् एतान् अभिनेतॄन् अथवा अभिनायकान् जानीमः एतस्य परिवारविषये अपि बहुधा चिन्तयामः भवत् एकस्य अथवा भवतः विषयः नास्ति अस्माकं युवा पीढ़ी अस्माकं ये युवछात्राः सन्ति युवछात्राः सन्ति ते सर्वे ताः सर्वाः नायकानां विषये जानन्ति कष्टं नास्ति तेषां रुचिः अस्ति तेषाम् इच्छा अस्ति जानन्तु दोषः नास्ति किन्तु यदि वयम् अस्माकं स्वतन्त्रता नायकान् न जानीमः केवलम् एतान् जानीमः तर्हि महान् दोषः महत् दुःखदायकम् एतत् ये केवलं मनोरञ्जनं कुर्वन्ति तान् तु जानीमः किन्तु मनोरञ्जनस्य कृते याः व्यवस्थाः सन्ति तासां निर्माणार्थं ये स्वस्य जीवनं दत्तवन्तः तान् यदि विस्मरामः एतत् दुर्भाग्यपूर्णं भवति अतः अस्माकं देशस्य ये वीराः सन्ति याः वीराङ्गनाः सन्ति येषां बलिदानकारणेन अद्य अस्माकं जीवनम् अस्ति अद्य अपि अस्माकं राष्ट्रं सुरक्षितम् अस्ति किमर्थम् अस्माकं वीराः करगिल सदृशस्थानेषु स्वस्य जीवनं बलिदानं कर्तुं तत्पराः सन्ति कदाचित् शत्रोः गुलिका आगच्छति जीवनं नष्टं भवति किमपि वक्तुं न शक्नुमः तथापि ते तत्र निवसन्ति राष्ट्रस्य रक्षणं कुर्वन्ति जीवनस्य एकम् एकं लघु खण्डमपि ते दत्वा राष्ट्रस्य रक्षार्थं तत्र तिष्ठन्ति परिवारः दूरे अस्ति पुत्रः पुत्री पत्नी सर्वे दूरे सन्ति किन्तु ते तत्र सीमा उपरि अस्माकं रक्षणं कुर्वन्ति तादृशी एव एका वीराङ्गना अस्ति महाराज्ञी लक्ष्मीबाई तस्याः जीवनम् अत्र अस्ति यदि कथानकं वर्तमानकालस्य तर्हि क्रियापदं वर्तमानकालस्य किन्तु यदि कथानकं भूतकालस्य तर्हि क्रियापदमपि भूतकालस्य वयम् अत्र पठामः अस्माकं देशः भारतवर्षम् अस्माकं देशः कः देश शब्दः पुल्लिङ्गे किन्तु भारतवर्षं शब्दः नपुंसके अस्माकं देशः भारतवर्षम् अथवा राष्ट्रशब्दः नपुंसकलिङ्गे अस्माकं राष्ट्रं भारतवर्षम् अस्माकं राष्ट्रं केषां राष्ट्रं मम राष्ट्रं मम राष्ट्रम् आवयोः राष्ट्रम् अस्माकं राष्ट्रं केषां राष्ट्रम् अस्माकं राष्ट्रं हमारा राष्ट्र मम एकस्य न भवत्याः भवतः एकस्य न अस्माकं मम अपि भवतः अपि भवत्याः अपि अस्माकं राष्ट्रं भारतवर्षं केषां राष्ट्रं भारतवर्षम् अस्माकं राष्ट्र भारतवर्षम् अस्माकं राष्ट्रं भारतवर्षं स्वतन्त्रम् अस्ति किन्तु कदा स्वतन्त्रः अभवत् सन् तम ईस्वीये वर्षे ईस्वी सन ईश्वरीये वर्षे न ईस्वीये वर्षे भारतदेशः स्वतन्त्रः अभवत् ईस्वी सन चलति ईस्वी सन 1947 ईस्वीये तमे मतलब उस वर्ष जब संख्या लिखी जाती है बड़ी संख्या होती है वहां पर तम लगाया जाता है उस वर्ष में 1917 टीएच इति लिखन्ति खलु आंग्लभाषायां 17 टीएच तस्य स्थाने संस्कृतभाषा संस्कृत हाँ तस्य स्थाने संस्कृतभाषायां तमः इति शब्दं लिखामः 47 तमे इति वदामः वयं 47 तमे वर्षे किन्तु विक्रम संवत्सरे न 47 अधिकं 19 अथवा 1947 तमे विक्रम संवत्सरे न ईस्वीये वर्षे भारतदेशः स्वतन्त्रः अभवत् भारतदेशः कदा स्वतन्त्रः अभवत्
श्रियवर्षे स्वतंत्रः अभवत्। दो तरह से बोल सकते हैं, आपको कठिनाई न हो इसके लिए पुस्तक में लिख दिया है 1997 तमे। सरलता के लिए आप ऐसा भी लिख सकते हैं, आपके लिए ही लिखा गया है। नहीं तो छोटी संख्या पहले 47 अधिकम 19 तमे वर्षे। आपको अभी पुस्तक के हिसाब से ही लिखना है, क्योंकि पुस्तक में आप जो पढ़ रहे हैं वही अप्लाई करेंगे। सर एक बार रिपीट कीजिए, 19 हाँ, 19 धन्यवाद। 47 अधिकम 19 तमे वर्षे भारत देशः स्वतंत्रः अभवत्। यदि भारत देशः अधुना स्वतंत्रः अभवत् तर्हि पूर्वं परतन्त्रः आसीत्। यदि परतन्त्रः आसीत् तर्हि अत्र शासनं कः अकरोत्? कः शासनम् अकरोत्? तिष्ठतु धैर्यं धरतु। कः शासनम् अकरोत्? आङ्ग्लः अत्र शासनम् अकरोत्। आङ्ग्लदेशीयः अत्र शासनम् अकरोत्। कौ शासनम् अकुरुताम्? आङ्ग्लौ शासनम् अकुरुताम्। के शासनम् अकुर्वन्? आङ्ग्लदेशीयाः अत्र शासनम् अकुर्वन्। अकरोत्, अकुरुताम्, अकुर्वन्, एकवचनं, द्विवचनं, बहुवचनं। प्रत्येकं वाक्यम् आगच्छति तत्र एवं प्रकारेण एकवचनं, द्विवचनं, बहुवचनं वयं स्वयं परिवर्तयामः, तर्हि उत्तमः भाषाभ्यासः भवति। अधुना अहं केवलम् एकं वाक्यं वदामि, किन्तु भवन्तः गृहकार्यसमये एतस्य परिवर्तनं कर्तुं शक्नुवन्ति। अभी मैं 1-2 वाक्य आपको करके दिखा रहा हूँ, लेकिन बाद में आपको इनके सभी वाक्यों को एकवचन, द्विवचन और बहुवचन में बदलना है, तो और आसानी से इस भाषा को भी आप समझ पाएंगे और इस पूरे पाठ को भी। अत्र के शासनम् अकुर्वन्? अत्र आङ्ग्लदेशीयाः शासनम् अकुर्वन्। अत्र आङ्ग्लदेशीयाः शासनम् अकुर्वन्। सुन्दरम्। एतस्य एकवचनं, द्विवचनं, बहुवचनं, त्रीणि अपि वचनानि कः वदति? आङ्ग्लदेशीयः। अहं प्रयत्नं करोमि। मीना मीना रावल। आङ्ग्लदेशीयः अत्र शासनम् अकुर्वत्। आङ्ग्लदेशीय अत्र शासनम् अकुर्वताम्। आङ्ग्लदेशीयाः अत्र शासनम् अकुर्वन्। एकवचने गड़बड़ अस्ति। अन्यः कः प्रयत्नं करोति? आङ्ग्लदेशीयः अत्र शासनम् अकुर्वत्। शासनम् अकुर्वत्। न। अकरोत् आचार्य। आङ्ग्लदेशीयः अस्ति वा पुल्लिङ्गम्? अस्ति वा महोदय? पुल्लिङ्गम् अस्ति, किन्तु क्रियापदे पुल्लिङ्ग् स्त्रीलिङ्ग् किमपि न भवति। आङ्ग्लदेशीयाः अस्ति पुल्लिङ्ग्। आङ्ग्लदेशीयौ, आङ्ग्लदेशीयाः। क्रियापदे दोषः अस्ति, तत् शुद्धम् अस्ति। क्रियापदस्य एकवचनं वदतु। कः? अकुर्वन्। आङ्ग्लदेशीयः अत्र शासनम् अकरोत्। सर्वे मौनं कुर्वन्तु। एकवारं संजय महोदय वदतु। आङ्ग्लदेशीयः अत्र शासनम् अकरोत्। करोति, करोति इकारं दूरे करोतु। करोत् अग्रे अस्थापयतु। अकरोत्। अकुर्वत् नास्ति। अकरोत्। द्विवचने अकुरुताम्। अकरोत्, अकुरुताम्, अकुर्वन्। सम्यक् अस्ति। अग्रिमं वाक्यमस्ति स्वाधीनतायै अनेकानि आन्दोलनानि अभवन्। किमर्थम् अनेकानि आन्दोलनानि अभवन्?
स्वाधीनतायै अनेकानि आन्दोलनानि अभवन्। हाँ, स्वाधीनतायै कानि अभवन्? स्वाधीनतायै आन्दोलनानि अभवन्। समीचीन। स्वाधीनता स्वतंत्रता पर्यायवाची शब्द। स्वतंत्रतायै अनेकानि आंदोलनानि अभवन्। स्वाधीनतायै अनेकानि आंदोलनानि अभवन्। स्वतंत्रतायै देशभक्ताः किम् अयच्छन्? स्वतन्त्रायै धनम् अयच्छन्। स्वतंत्रतायै देशभक्ताः धनम् अयच्छन्। एतस्य वाक्यस्य एकवचनं कः करोति? देशभक्तः धनम् अयच्छत्। समीचीनं। स्वतंत्रतायै देशभक्तः धनम् अयच्छत्। द्विवचनं स्वतन्त्रायै देशभक्तौ धनम् अयच्छताम्। स्वतंत्रतायै देशभक्तौ धनम् अयच्छताम्। बहुवचनं तु अस्ति एव। अयच्छन्। अयच्छन् इत्युक्ते किम्? नहीं मिला, नहीं मिला। दे दिया। सुन्दरं। जागृति महोदय किं वदति? अयच्छन् अयच्छन् का बहुवचन। मुझे लगा देना लगा। हाँ, तो क्या अर्थ हुआ? स्वतंत्रता के लिए देशभक्तों ने धन दे दिया। धन दे दिया, ठीक है। धनम धन दिया, सम्यक् अस्ति। युवकाः स्वतन्त्रतायै युवकाः किम् अकुर्वन्? युवकाः स्वप्राणान् अत्यजन्। स्वतन्त्रतायै देशभक्ताः किम् अकुर्वन्? प्राणान् अकुर्वन्। स्वतन्त्रायै युवकाः स्वप्राणान् अत्यजन्। स्वतन्त्रतायै युवकाः स्वप्राणान् अत्यजन्। भगत सिंहः प्राणम् अत्यजत्। राजगुरुः प्राणम् अत्यजत्। सुखदेवः प्राणम् अत्यजत्। राजगुरुः, सुखदेवः, भगत सिंहः च एते युवकाः स्वप्राणान् अत्यजन्। चन्द्रशेखरः प्राणम् अत्यजत्। रासबिहारी बोस महोदयः प्राणम् अत्यजत्। एतौ क्रान्तिवीरौ प्राणान् अत्यजताम्। स्वतन्त्रतायै देशभक्ताः धनम् अयच्छन्। देशभक्ताः किम् अकुर्वन्? देशभक्तः धनम् अयच्छन्। स्वतन्त्रतायै देशभक्ताः धनम् अयच्छन्। युवकाः प्राणान् अत्यजन्। युवकाः किम् अकुर्वन्? युवकाः इत्युक्ते केवलं पुरुषाः एव न, महिलाः अपि आसन्। तेषु अथवा तासु एका प्रमुखा वीराङ्गना आसीत्। एका सेनानायिका आसीत्। का आसीत्? लक्ष्मीबाई एका प्रमुखा सेनानायिका आसीत्। लक्ष्मीबाई का आसीत्? लक्ष्मीबाई आसीत्। तस्याः जनकः कस्मिन् राज्ये अवसताम्? जनकः जननी च कस्मिन् राज्ये अवसताम्? जनकः जननी च बिठूर राज्ये अवसताम्। बिठूर राज्य में अवस्था। तस्याः जनकः बिठूर राज्ये अवसत्। तस्याः जननी बिठूर राज्ये अवसत्। तस्याः जननी जनकः च बिठूर राज्ये अवसताम्। तस्याः अवसताम् मतलब
तस्याः परिवारजनाः बिठूर राज्ये अवसन्। वही बता रहा हूं मैं, अवसत निवासम अकरोत, रहते थे। तस्याः जननी जनकः च द्विवचनम, माता पिता, उसके माता पिता बिठूर राज्य में रहते थे। वसति एतस्य अर्थम जानन्ति? तस्य भूतकालः अवसत्, वसतः एतस्य भूतकालः अवसताम्। लक्ष्मीबाई शस्त्रज्ञाने निपुणा आसीत्। लक्ष्मीबाई अश्वारोहणे च निपुणा आसीत्। लक्ष्मीबाई शस्त्रज्ञाने अश्वारोहणे च निपुणा आसीत्। लक्ष्मीबाई कस्मिन् कस्मिन् निपुणा आसीत्? लक्ष्मीबाई निपुणा आसीत्। तस्याः विवाहः केन सह अभवत्? तस्याः लक्ष्मीबाई अस्ति आसीत्, तस्याः विवाह गंगाधररावेण सह अभवत्। तस्याः पतिः आसीत् गंगाधररावः, किन्तु गंगाधररावस्य असमये एव मृत्युः अभवत्। आङ्ग्लजनाः छलद्वारा तस्य वधं कृतवन्तः अथवा रोगकारणेन तस्य मृत्युः अभवत् इति संशयः अस्ति इतिहासे, किन्तु असमये, समयात् पूर्वम् एव तस्य मृत्युः अभवत्। यदा तस्य मृत्युः अभवत्, गंगाधररावस्य मृत्युः अभवत्, तदा तस्य पुत्रः बहु लघुः आसीत्। पुत्रः वयस्कः न आसीत्, राजा बनने के योग्य वयस्कः न आसीत्। अतः आङ्ग्लसेनानायकः, आङ्ग्लसेनापतिः ह्यूरोजः इति नाम अस्ति सेनानायकस्य, सः अकथयत् राज्ञी लक्ष्मीबाई आत्मसमर्पणं करोतु। राज्ञी लक्ष्मीबाई किं करोतु? आत्मसमर्पणं करोतु। किन्तु वीरांगना लक्ष्मीबाई अनीता महोदया, पीछे से शोर बहुत हो रहा है। अनीता सेलारिया, अनीता महोदया म्यूट करो, तो पृष्ठतः ध्वनि ही बहु अस्ति। आप जहां पर बैठते हैं वहां पर आसपास देखिए ध्वनि न हो। आप पढ़ने के लिए बैठते हैं, हम जब माइक खोलते हैं हमारे माइक से किसी को भी असुविधा न हो, ये हमारा कर्तव्य है। यदि आप कहीं पर कभी ट्रैवल में हैं, क्लास सुन रहे हैं, यात्रा में और कहीं, आप सुनिए, किंतु अपना माइक को कंट्रोल रखिए। और कहीं बाजार है, सुनते हैं, चिंता नहीं, सुन सकते हैं, लेकिन माइक तभी खोलिए जब आप शांत जगह पे हो। हमारे कान पढ़ने में सुविधा तो हो, लेकिन असुविधा किसी को भी ना हो। राज्ञी लक्ष्मीबाई आत्मसमर्पणं करोतु इति आङ्ग्लसेनानायकः अवदत्। आङ्ग्लसेनानायकः यदा अवदत् तर्हि लक्ष्मीबाई उक्तवती, लक्ष्मीबाई अवदत्, किम् अवदत्? भारतीया नारी प्राणान् त्यजति किन्तु शत्रोः सम्मुखे, शत्रुजनस्य सम्मुखे आत्मसमर्पणं न करोति, पराधीनता स्वीकारं न करोति। सा स्वतंत्रतापूर्वकं मृत्योः स्वीकारं करोति, मृत्युं स्वीकरोति, किन्तु पराधीनतां न स्वीकरोति। अनन्तरं सा किमुक्तवती? झांसी राज्यं मम अस्ति। गंगाधररावः झांसी राज्यस्य राजा अस्ति, सः मम पतिः अस्ति। अधुना गंगाधररावस्य मृत्युः अभवत्, गंगाधररावः नास्ति। गंगाधररावः झांसी राज्यस्य राजा आसीत्, अहं झांसी राज्यस्य उत्तराधिकारिणी अस्मि। अतः झांसी राज्यं मम अस्ति, अहं झांसी राज्यं न दास्यामि, मैं झांसी राज्य नहीं दूंगी, झांसी मेरा राज्य है, झांसी राज्य मेरा है, मैं मेरी झांसी नहीं दूंगी इति। सा आंग्लजनैः सह युद्धं कृतवती, भीषणं युद्धम् अकरोत्, भयंकरं युद्धम् अकरोत्। अन्ते सा प्राणान् अत्यजत्। अद्यापि झांसी दुर्गे गुंजिताः स्वराः, गुंजितान् स्वरान् जनाः स्मरन्ति।
झांसी राज्ये भीषणं युद्धम अभवत्। युद्ध समय झांसी महाराज्ञी एतस्याः स्वराः गुंजिताः। उस समय युद्ध के समय जो गूंजे हुए स्वर थे, आवाजें थी, उस युद्ध में जो लड़ाई में एक दूसरे के ऊपर जो शब्द प्रहार किए गए थे, बाणों के साथ में, तलवार के साथ में, बंदूकों के साथ में, उन स्वरों को अद्य अपि आज भी जनाः स्मरन्ति, लोग याद करते हैं। झांसी की जो लड़ाई हुई थी, उस लड़ाई में जो शब्द घोष हुए थे, जय घोष हुए थे, उन जय घोष को, उन स्वरों को आज भी हम सब याद करते हैं। एषः पाठः अत्र संपन्नः भवति। तो पाठे अभ्यास कार्यम अस्ति। इन वाक्यों को मैंने एक दो वाक्य आपको मैंने करके दिखाए, एक वचनम, द्विवचनम, बहुवचन। झांसी राज्यम मम अस्ति, अहम झांसी राज्यम न दास्यामि। अग्रे अस्ति वाक्यम, सा आंग्लजनैः सह भीषणं युद्धम अकरोत्। एतस्य वाक्यस्य द्विवचने परिवर्तनं, बहुवचने परिवर्तनं कर्तुं शक्नुवन्ति खलु? आम आचार्य, कर सकते हैं। आचार्य जी। हाँ, एवं अन्यानि अपि वाक्यानि सन्ति, तेषां वाक्यानां द्विवचने बहुवचने च परिवर्तनं। जो भूतकाल के वाक्य आए जैसे अवसताम, एतस्य एकवचने तथा बहुवचने परिवर्तनम। जब एक वचन परिवर्तन करते हैं तो ध्यान रखना है कि वाक्य में जो शब्द प्रयोग करें कर्ता पद, वो एक वचन में ही होना चाहिए। तस्याः जनकः जननी च अवसत, ऐसा करके केवल खाना पूर्ति नहीं करना। तस्याः जनकः अवसत, एक वचनम अस्ति क्रियापदे तर्हि शब्दस्यापि एक वचनम, क्रियापदम द्विवचने तर्हि कर्तापदमपि द्विवचने। एवं एतस्य अभ्यासं वयं कुर्मः। अभ्यास प्रश्नाः सन्ति अत्र, तानपि वयं पूर्णान् कुर्मः। यदि आवश्यकता अस्ति तर्हि आगामी वर्गे पुनः एतस्य अहम् अभ्यासं कारयामि, नास्ति तर्हि भवन्तः पाठं पूर्णं कुर्वन्तु। अत्र प्रश्नाः सन्ति। प्रथमं, पाठस्य आधारेण उत्तराणि लिखन्तु। भारतवर्षः कस्मिन् वर्षे स्वतन्त्रः अभवत्? उत्तरम् उदाहरणपूर्वकं लिखितमस्ति। एवं अन्यान् अपि प्रश्नान् वयं पठामः, उत्तराणि लिखामः। अग्रे अस्ति ध्यानेन पठन्तु। क्रियापदकोष्ठकं पठन्तु, तस्य उत्तराणि अधः लिखन्तु। रमेशः पुस्तकम् अपठत्। रमेश अस्ति अथवा सीता, सीता पुस्तकम् अपठत्। तर्हि अत्र द्विवचनं न लेखनीयं। रमेशः, सीता, च नास्ति, स्लैश अस्ति चिह्नम्, अथवा अस्ति। रमेशः, सः अथवा सा। अग्रे पश्यतु, तृतीयं वाक्यं, रमेशः सीता च पुस्तकम् अपठताम्। रमेशः सीता सर्वेशः च अपठन्। किं त्वं पुस्तकम् अपठः। किं यूयं पुस्तकं? सप्तमं वाक्यम्, किम् आवां पुस्तकम्? तर्हि प्रश्नं सम्यक् पश्यन्तु, उत्तराणि लिखन्तु। अग्रे अस्ति कः कुत्र अगच्छत्? अहं ग्रीष्मकाले काशीम् अगच्छम्। सप्तमं वाक्यम्, आवां गतवर्षे जयपुरम् अगच्छाव। द्वादशं वाक्यं, ताः बालिकाः गतवर्षे पठनाय गुरुकुलम् अगच्छन्। अत्र सत्यम्, अत्र भूतकालस्य क्रियारूपाणि सन्ति, इतररूपाणि लिखन्तु। अभवत् एकवचने अस्ति, तर्हि द्विवचनं, बहुवचनं अभवतन्। कः अस्ति? अभवतन्। अभवन्। जागरूकतया लिखन्तु, सजगतया। अभवत्, अभवताम्, अभवन्। सम्यक्। एवमेव तृतीयमस्ति अत्यजन्। एकवचनं द्विवचनं वदन्तु।
अत्यजत अत्यजत अत्यजताम अत्यजन। चतुर्थम अस्मरताम एकवचनम अस्मरन् एकवचने अस्मरत नास्ति अस्मरत् चिह्नस्य भेदः अस्ति। पंचमम् अकरोत् अकुर्वन् जागृति महोदय पुनः वदतु। अकुरुताम् अकुर्वन् हाँ अकरोत् अकुरुताम् अकुर्वन् अकुर्वन् समीचीनम्। आसीत् चंद्रिका महोदय आसीत् आस्थाम् आसन् आसन् समीचीनम्। इतर रूपाणि लिखन्तु। अग्रे अस्ति अधो निर्दिष्टानि रूपाणि पुरुष अनुगुणं विभजन्तु। पुरुषानुगुणं विभाजं कुर्वन्तु। अकरोत् कः पुरुषः? प्रथम पुरुष एकवचन। अकरवम् अकरोमिति न भवति अकरवम् अकरवम् कः पुरुषः? उत्तम पुरुष बहुवचन। अयच्छः उत्तम पुरुष बहुवचनम् एक वचन नहीं, उत्तम पुरुष एक वचन। हाँ एक वचनम् अस्ति। अयच्छः कः पुरुषः? मध्यम पुरुष एक वचन। तर्हि पुरुष अनुगुणं विभाजनम्। अग्रे अस्ति एतानि वाक्यानि भूतकाले परिवर्तयन्तु। भूतकाले लिखन्तु। सः पाठं पठति सः पाठं एतम् अभ्यासं भवन्तः वाक्यव्यवहारपुस्तके अपि कृतवन्तः। सत्यं खलु? तर्हि कठिनं नास्ति। अस्तु अग्रे अस्ति अभ्यासः षोडशः पाठः। तर्हि अत्र पर्यन्तम् अभ्यासकार्यमस्ति। कर्तुं शक्नुवन्ति? अधुना एकवारं वयं शान्तिपाठं कुर्मः। ये गन्तुम् इच्छन्ति गच्छन्तु। यस्य प्रश्नः अस्ति सः स्थातुं शक्नोति। शान्तिमन्त्रं वदामः, सम्यक् उपविशामः। सर्वे म्यूट् कुर्वन्तु कृपया। ॐ सर्वे भवन्तु सुखिनः। ॐ सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमः। सभी को सादर नमस्ते। नमो नमः। नमो नमः आचार्य महोदय। धन्यवाद। धन्यवाद। स्वागतम् आचार्य। प्रश्न? हाँ अहं वदामि। आमां वदतु। कुत्रचित् का अर्थ क्या होता है? किं त्वम् अपि य कुत्रचित् अगच्छः। मुझे ये सेंटेंस का मीनिंग ही नहीं समझा। इस सेंटेंस का अर्थ नहीं समझा या वाक्य का, शब्द का? कुत्रचित् का तो मीनिंग समझा ही नहीं और वो सेंटेंस भी नहीं समझा मुझे। किम त्वम अपि य। अच्छा कल तुम कहाँ थे ऐसा? कुत्रचित् का मतलब है कहीं पर। ओके तो इसका अर्थ ऐसा होगा क्या सर? कल क्या आप कहीं गए थे? हाँ कल क्या तुम कहीं पर गए थे? आचार्य जी तुम, आवाज आ रही मेरी? हाँ कल आप कहीं गए थे क्या, ऐसा हुआ क्या? हाँ ऐसा ही होगा। कल क्या कहीं तुम गए थे? धन्यवाद आचार्य जी। स्वागतम। और किसी का कुछ प्रश्न हो? आचार्य कुछ शंका पूछनी थी। हाँ पूछो। जो वर्तमान काल में अ से शुरू होने वाले क्रियापद है ना, वो भूतकाल में वो अ ही रहते हैं ना?
आ हो जाते, आ धन्यवाद। आ हो जाते, आगच्छति, आगच्छत। धन्यवाद आचार्य। नमो नमः आचार्य जी। नमो नमः, स्वागतम्। अस्तु तर्हि अन्येषां प्रश्नाः न सन्ति, वर्गं सम्पन्नं कुर्मः। अस्ति तर्हि पृच्छन्तु। नमो नमः आचार्य, धन्यवाद। स्वागतम, नमो नमः। सर एक पूछने का था। हाँ जरूर पूछिए। सर वो अभ्यास 112 में त्वम और ये मीन्स पर्याय दिए जाना तू, जानी ही, जानानी, जानीताम, तो त्वम में जानी ही कैसे आता है वो मुझे समझ में नहीं आया। हाँ, त्वम का जो है क्रियापद जानाती है, उसका मैं भेज नहीं पाया, आप लोगों को भेजने कहा था, मैं ग्रुप में भेजता हूँ करके। अच्छा। जाना तू का ऐसा ही बनता है, जाना तू, जानीताम, जानन्तु, ये विशेष क्रियापद है। मध्यम पुरुष में जानी ही, जानीतम, जानीत। आज प्रयास करता हूँ, आज हो सके तो मैं भेज देता हूँ। मुझे कुछ सर वो 8 स्पेशल क्रियापद हैं, वो सब भेजेंगे आप स्क्रीनशॉट? हाँ भेजता हूँ, मैंने बोला था, लेकिन थोड़ा योग दिन की ये व्यस्तता थी तो भेज नहीं पाया, भेजता हूँ। कर्म कर का अर्थ क्या है सर? कर्म कर, कर्म कर, कर्मचारी। ओके, धन्यवाद। स्वागतम्। महोदय ध्वनिः स्पष्टः नास्ति, आवाज स्पष्ट नहीं। अभी आ रही है? हाँ हाँ सम्यक। निरतः क्या बोला था आपने? और तो मैंने कंटिन्यू, लगा हुआ। निरत मतलब लगा हुआ, जो काम में कंटिन्यू है। अच्छा ठीक है, स्वागत। धन्यवाद। स्वागतम। हाँ जी। आपका ग्रुप अलग है क्या, व्हाट्सएप ग्रुप? मेरा अलग नहीं है, प्रमाण पत्र का एक ग्रुप बना हुआ है। आप नहीं है तो मेरा नंबर नोट मैं कीजिए। उसमें हूँ, लेकिन आपका कभी कुछ दिखाई नहीं दिया। हाँ, मैं अभी संदेश ज्यादा नहीं भेजता हूँ, केवल ये वर्ग की सूचना आती है, लिंक भेजता हूँ। लिंक आपको मिलती है? मेरे साथ मेरी नातिन है तो मैं बोल नहीं सकती। हाँ कोई बात नहीं, ये मेरा नंबर मैं भेज रहा हूँ। इस नंबर पे एक बार आपका नंबर लिख के भेज दीजिए, यदि नहीं है तो मैं ऐड कर दूंगा। ओके सर। ये नीचे नंबर है, सही नंबर लिखा हुआ है। हाँ, उस पे आप नंबर भेज दीजिए। यदि आप उस ग्रुप में नहीं है तो मैं आपको लिंक भेज दूंगा। ओके ठीक है। आपने अक्षिपद का क्या मतलब बताया था? अक्षिपद, अक्षिपद मतलब फेंका। स्वागतम। नमो नमः, शुभ रात्रि, शुभ संध्या। नमो नमः आचार्य, धन्यवाद। स्वागतम आचार्य। स्वागतम, नमो नमः। नमो नमः आचार्य, धन्यवादः। स्वागतम, नमो नमः। नमो नमः गुरुजी। नमो नमः, स्वागतम।